अष्टादशं दशकं 18 पृथुचरितम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यतितमतिः स राजवर्यः त्वत्पादे निहितमनावनं गतोऽभूत्। पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात्खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दतोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः। विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यै परिणुत भाविभूरिवीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समामकार्षीः। भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुधुहस्त्वम्। आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमखयेत्यनीचवेषः हृत्वाश्वं तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तम् वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वम्। तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्टाः सनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमघमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन्। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। श्रीगुरुवायूरप्पा शरणं श्रीहरये नमः।